श्रीमद्रामायणे बालकांडे एकोनषष्टितमः सर्गः। उक्तवाक्यन्तु राजानं कृपया कुशिकात्मजः अब्रवीन्मधुरं वाक्यं साक्षात् चण्डालरूपिणम्। ऐक्ष्वाक स्वागतं वत्स जानामि त्वां सुधार्मिकम्। शरणं ते भविष्यामि मा भैषीः नृपपुङ्गवा। अहमामन्त्रये सर्वान् महर्षीन् पुण्यकर्मणः यज्ञसाह्यकरान् राजन् ततो यक्ष्यसि निर्वृतः। गुरुशापकृतं रूपं यदिदं त्वयि वर्तते अनेन सह रूपेण सशरीरो गमिष्यसि। हस्तप्राप्तमहं मन्ये स्वर्गं तव नराधिप यस्त्वं कौशिकमागम्य शरण्यं शरणागतः। एवमुक्त्वा महातेजाः पुत्रान् परमधार्मिकान् व्यादिदेशमहाप्राज्ञान् यज्ञसंभारकारणात् सर्वान् शिष्यान् समाहूय वाक्यमेतदुवाचः। सर्वान् ऋषिगणान् वत्साः आनयध्वं ममाग्नया सशिष्यसुहृदश्चैव सर्त्विजः स बहुश्रुतान्। यदन्यो वचनं ब्रूयात् मद्वाक्यबलचोदितः तत्सर्वमखिलेनोक्तं ममाख्येयमनादृतम्। तस्य तद्वचनं श्रुत्वा दिशो जग्मुः तदाज्ञया आजग्मुरथदेशेभ्यः सर्वेभ्यः ब्रह्मवादिनः। ते च शिष्याः समागम्य मुनिं ज्वलिततेजसं ऊचुश्च वचनं सर्वे सर्वेषां ब्रह्मवादिनां। श्रुत्वा ते वचनं सर्वे समायान्ति द्विजातयः सर्वदेशेषु चागच्छन् वर्जयित्वा महोदयम्। वासिष्ठं तच्छतं सर्वं क्रोधपर्याकुलाक्षरं यदाह वचनं सर्वं शृणुत्वं मुनिपुङ्गव। क्षत्रियो याजको यस्य चण्डालस्य विशेषतः कथं सदसि भोक्तारः हविः तस्य सुरर्षयः। ब्राह्मणा वा महात्मानः भुक्त्वा चण्डालभोजनं कथं स्वर्गं गमिष्यन्ति विश्वामित्रेण पालिताः। एतद्वचननैष्ठुर्यम् ऊचुः संरक्तलोचनाः वासिष्ठा मुनिशार्दूल सर्वे ते समहोदयाः। तेषां तद्वचनं श्रुत्वा सर्वेषां मुनिपुङ्गवः क्रोधसंरक्तनयनः सरोषमिदमब्रवीत्। ये दूषयन्त्यदुष्टं मां
तप उग्रं समास्थितं भस्मीभूता दुरात्मानः भविष्यन्ति न संशयः। अद्यते कालपासेन नीता वैवस्वतक्षयं सप्तजातिशतान्येव मृतपाः सन्तु सर्वशः। स्वमांसनियताहाराः मुष्टिकानाम निर्घृणाः विकृताश्च विरूपाश्च लोकाननुचरं क्विमान्। महोदयस्तु दुर्बुद्धिः मामदोष्यं ह्यदोषयत्। दूषितः सर्वलोकेषु निषादत्वं गमिष्यति। प्राणातिपातनिरतः निरनुक्रोशताङ्गतः दीर्घकालं मम क्रोधात् दुर्गतिं वर्तयिष्यति। एतावदुक्त्वा वचनं विश्वामित्रो महातपाः विरराम महातेजाः ऋषिमध्ये महामुनिः। इति श्रीमद्रामायणे बालकाण्डे एकोनषष्टितमः सर्गः सम्पूर्णः।